उत्तरे द्वितीयासनं वायव्यां तृतीयासनं दक्षिणे तत्र ब्रह्मोपवेशनं वा ब्रह्मा पूजनं वा ओम ब्रह्मज्ञानां प्रथमां पुरस्ताद्विश्रीमतः सुरुजोभ्येन आगः रुद्रो उपमो अस्यो विष्ठः सतश्चो निवसतश्च विवः अणिमाद्य अष्टशक्ति सहित ब्रह्मणे नमः सर्वोपचारार्थे दण्डाक्षरपुष्पाणि समर्पयामि प्रार्थयित यावत् कर्म समाप्यते तावद्वं ब्रह्मा भवामि इति प्रतिवदनं ब्रह्मानुज्ञात उत्तरे प्रणिता प्रणयनम् ब्रह्माजी ત્યાં જ હાજર છે એમની આજ્ઞા લેજો ભો બ્રહ્મન અપહ પ્રણેસ્યામિ ઓમ પ્રણયો ઇતિ બ્રહ્માનુજ્ઞાત ભામકરેણ પ્રણિતા સંગૃહ્ય દક્ષિણકરેણ સ્વાત્વગમ જલમ પ્રપૂર્ય ભૂમો વાયવ્યાસને નિધાય અનામિકયા જલમ આલભ્ય ઉત્તરદોગ્નેઃ સ્થાપયેત बहिः प्रदक्षिणमग्नेः परिस्तरणं तच्च प्राग उदगग्रैः दक्षिणतः पागग्रैः प्रत्यग उदगग्रैः उत्तरतः प्रागग्रैः अर्धवत्पात्रासादनं पवित्रच्छेदनादरवास्त्रयः पवित्रद्वे प्रोक्षणीपात्रम् आज्यस्थाली चरुस्थाली सम्मार्जनकुशाः पञ्च उभयमनकुशाः सप्त समीरत्रीश श्रुव श्रुग आज्यं तण्डुलाः पूर्णपात्रं दक्षिणाभरो वा अन्यानि होमोक्तानि प्रधान द्रव्यसहितानि पवित्रव्यानि पवित्रच्छेदनेः पवित्रीकरणं द्वयोः पवित्रयो उपरि उदकग्रं पवित्रत्रयं निधाय द्वयो मूलेन द्वौ कुशौ प्रदक्षिणीकृत्य त्रयाणां मूलाग्राणि एकीकृत्य नखैरस्पृशन् अनामिकाङ्गुष्ठेन द्वयोरग्रे प्रादेशमात्रे छेदयेत द्विग्राह्ये तिनि अन्य च उत्तरक्षिपेत प्रोक्षणी संस्कारः प्रोक्षणी पात्रे सपवित्रहस्तेन त्रिवारं प्रणीतोदकम् आसिञ्च्य पात्र अन्तरेण अन्यजलं प्रपूर्य भूमौ वायव्यासने वा द्वितीयासने निधाय वामकरे पवित्राग्रं दक्षिणे पवित्रयो मूलं कृत्वा मध्यतः पवित्राभ्यां तिरुत्पवनम् उत्पवनं प्रोक्षणीनां सभ्यहस्तेकरणं दक्षिणहस्तोत्थानं कृत्वा मध्य अनामिका अंकुलय मध्य मनवाभ्याम् अपाम् उदिङ्गनं प्रणीतोदकेन पवित्राभ्यां प्रोक्षण्याः प्रोक्षणं प्रोक्षण्योदकेन आज्यस्थाल्या प्रोक्षणं चरुस्थाल्याः प्रोक्षणं सम्मार्जनकुशानां प्रोक्षणं उभयनकुशानां प्रोक्षणं समेदां प्रोक्षणं श्रुवस्य प्रोक्षणं शुचः प्रोक्षणं आज्यस्य प्रोक्षणं तण्डुलानां प्रोक्षणं पूर्णपात्रस्य प्रोक्षणं उपकल्पनीयानां प्रोक्षणं असञ्चरे प्रदानमध्ये द्वितीयासन सहितं प्रोक्षणीनां निधानं पवित्रे प्रोक्षण्यां निधाय आज्यस्थाल्याम् आज्यनिर्वापः चरुस्थाल्यां तण्डुलप्रक्षेपः तस्य त्रिः प्रक्षालनं चरुपात्रे पवित्राभ्यां त्रिः प्रणीतोदकम् आसिञ्च्य पवित्रे प्रोक्षण्यां निधाय दक्षिण ब्रह्मणा आज्यादिश्रयणं मध्ये चरोरधिश्रयणं द्वयोरुक्पद
પર્યગ્નિકરણ કરી પછી આપણે ઉત્તરતા વૃત્તિ કરી દઈએ ત્યાં થઈ જાય.